परा देवता परां बीजं ह्रीं शक्तिः क्रों कीलकं यारळवशेषतः वो मनुष्यः भगवन्तं वरसिद्धिविनायकस्वामी देवता प्राणः इह प्राणः अस्मत्कुम्भे बिम्बे उत्तरं स्वाहा वरसिद्धिविनायकस्वामिने नमः आवाहितो भव स्थापितो भव सन्निरुद्धो भव अवरुद्धो भव वरदो भव स्वामिन्ने सर्व जगन्नाथ यावत् पूजा अवसानकं तावत् त्वं प्रीतिभावेन कुम्भे बिम्बेऽस्मिन् सन्निधिं कुरु वरसिद्धिविनायकस्वामिने नमः आवाहयामि जिल्लेट फूल इंडिया बजाज టెంకాయలే లేవంట చూడారంటే ఆవాహయామి ఆసనం సమర్పయామి స్పూన్లో నీళ్లు తీసుకోండి